शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानामेकदन्तमुपास्महे सरस्वती नमस्तभ्यं वरदे कामरूपिणी सिद्धारम्भं करिष्यामि सिद्धिर्भवतु मे सदा पद्मपत्र विशालाक्षी पद्मकेशशिवर्णिने नित्यं पद्मालयां देवी सा मां पातु सरस्वती भगवती भारते पूर्णेन्दुबिम्बानना पूज्याय राघवेन्द्राय सत्यधर्मरताय च भगतां कल्पवृक्षाय नमतां कामधेनवे गुरुब्रह्मा गुरुविष्णुः गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। गणानां त्वा गणपतिगं हवामहे कविं कवीन उपमस्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनश्वन्वन्नोतिभिसीदसादनम् उत्तिष्ठन्तु भूतपिशाचा एते भूमिबालका एतेषामविरोधेन ब्रह्मकर्म समारभे अकालभृत्यहरणं सर्वव्याधिनिवारणं समस्त पापक्षयकरं श्री लक्ष्मी वेंकटेश्वर स्वामी वारि पादोदकं पावनं शुभं शतमानं भवति शतायुः पुरुषस्तायुष्येवेन्द्रिये प्रतिष्ठति। गंगे च यमुने च युवा गोदावरी सरस्वती नर्मदा सिंधु कावेरी जलस्मिन् सन्निधौ कुरु आदित्याय च सोमाय मंगलाय बुधाय च गुरु शुक्र शनिभ्यश्च राहुवे केतवे नमः। अपवित्र पवित्रो वा सर्ववस्थांगतोऽपि वा याः सर्वे पुण्डरीकाक्षं समाभ्यन्तरशुचिः कलशस्य मुखे विष्णुकण्ठे रुद्रसमर्शिता मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणर्षिता कुक्षौ तु सागरः सर्वे सप्तदीपा वसुन्धरा ऋग्वेदो यजुर्वेदो सामवेदो अथर्वणः अंगैश्च सहिताः सर्वे कलशाम्बुसमर्शिता यानि कानि च पापानि जन्मान्तरकृतानि च तानि प्रणक्ष्यन्ति प्रदक्षिणं पदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवः त्राहि मां कृपया देवा शरणागतवत्सला अन्नदा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्य भवेन रक्ष रक्ष जनार्दन श्रियस्कान्ताय कल्याण निधये निधयेक्षिणां श्रीमद्वेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तुते मङ्गलं कौसलेन्द्राय महनीय गुणात्मने चक्रवर्ती तनोजाय सार्वभौमाय मङ्गलम् योपां पुष्पं वेद पुष्पवान् प्रजावान् पशवान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति यो अग्नेरायतनं वेद आयतनवान् भवति आपो वै अग्नेरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति असंवैतपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपत आयतनं वेद आयतनवान् भवति आपो वै अमुष्यतपत आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणाम् आयतनं वेद आयतनवान्
आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद योत्सनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति किं तद्विष्णोर्बलमाहुः कादिप्त्यक्किं परायणम् एको यद्धारयद्देवः रेजति रोदसी उभे वाताद्विष्णोर्बलमाहुः कादिप्त्यक्किं परायणम् एको यद्धारयद्देवः रेजति रोदसी उभे वाताद्विष्णोर्बलमाहुः अक्षराद्युच्यते त्रिपदाद्धारयद्देवः यत्तिष्ठोरेकमुत्तमम् राजाधिराजाय प्रसज्य साहिने नमो वयं वै ईश्वराय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै ईश्वरो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्तुरो नमः ओम शांति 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 ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् महादेवी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् ओम हरि ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् मापो ज्योतिरसामृतं ब्रह्म भूर्भुवः स्वः।